శ్రీ గురుభ్యో నమః. హరి ఓం గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాం ఉపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనశృణ్వన్ నోతిభిः సేదసాదనం ప్రణో దేవీ సరస్వతీ వాజేభిర్వాజినీవతి ధీనామభిత్రయవతు. గణేశాయ నమః. సరస్వత్యై నమః. శ్రీ గురుభ్యో నమః. హరి ఓం. భద్రం కర్ణేభిః శృణుయామ దేవాః. భద్రం పశ్యేమాక్షభిర్యజత్రాః. స్థిరైరంగైస్తుష్టువాగుంసస్తనూభిः వ్యశేమ దేవహితం యదాయుః. స్వస్తి న ఇంద్రో వృద్ధశ్రవాః. స్వస్తి నః పూషా విశ్వవేదాః. స్వస్తి నస్తార్క్ష్యో అరిష్ఠనేమిః. స్వస్తి నో బృహస్పతిర్దధాతు. ఓం శాంతి శాంతి శాంతి. నమస్తే గణపతయే. త్వమేవ ప్రత్యక్షం తత్వమసి. త్వమేవ కేవలం కర్తాసి. త్వమేవ కేవలం ధర్తాసి. త్వమేవ కేవలం హర్తాసి. త్వమేవ సర్వం ఖల్విదం బ్రహ్మాసి. త్వం సాక్షాద్ ఆత్మాసి నిత్యం. ఋతం వచ్మి సత్యం వచ్మి. అవత్వం మాం అవవక్తారం అవశ్రోతారం అవదాతారం అవధాతారం అవానోచ్చానమవశిష్యం అవపశ్చాతాత్ అవపురస్తాత్ అవోత్తరతాత్ అవదక్షిణాతాత్ అవచోర్ధ్వాతాత్ అవాధరతాత్. సర్వతో మాం పాహి పాహి సమంతాత్. త్వం వాంగ్మయస్త్వం చిన్మయః. త్వమానందమయస్త్వం బ్రహ్మమయః. త్వం సచ్చిదానందాద్వితీయోసి. త్వం ప్రత్యక్షం బ్రహ్మాసి. త్వం జ్ఞానమయో విజ్ఞానమయోసి. సర్వం జగదిదం త్వత్తో జాయతే. సర్వం జగదిదం త్వత్తస్థిష్ఠతి. సర్వం జగదిదం త్వయి లయమేష్యతి. సర్వం జగదిదం త్వయి ప్రత్యేతి. త్వం భూమిరాపో నలో నిలో నభః. త్వం చత్వారి వాక్పదాని. త్వం గుణత్రయాతీతః. త్వం అవస్థాత్రయాతీతః. త్వం కాలత్రయాతీతః. త్వం మూలాధారస్థితోసి నిత్యం. త్వం శక్తిత్రయాత్మకః. త్వాం యోగినో ధ్యాయంతి నిత్యం. త్వం బ్రహ్మాస్త్వం విష్ణుస్త్వం రుద్రస్త్వం ఇంద్రస్త్వం అగ్నిస్త్వం వాయుస్త్వం సూర్యస్త్వం చంద్రమాస్త్వం బ్రహ్మ భూర్భువస్సు వరోం. గణాదీం పూర్వముచ్చార్య వర్ణాదీం తదనంతరం అనుస్వారః పరదరః. అర్ధేందులసితం తారేణ రుద్ధం. ఏతత్తవ మనుస్వరూపం. అకారః పూర్వరూపం. అకారో మధ్యమరూపం. అనుస్వారశ్చ ఆంత్యరూపం. బిందురుత్తరరూపం. నాథః సంధానం. సగుంహితా సంధిః. సైషా గణేశ విద్యా గణక ఋషిః. నిశ్రుత్ గాయత్రీ ఛందః. గణపతిర్దేవతా.
दुर्गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं पदं च वरदं हस्तेर्बिभ्राणं मूषगध्वजम् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससम् अष्टगन्धाङ्गं रक्तपुष्पैर्बोधितम् भक्तानुकम्पितं देवं जगत्कारणमच्युतम् आविर्भूतं प्रसृष्ट्यादो प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां परः। नमो बृहस्पतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। ॐ निधनपतये नमः निधनपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः स्वर्णाय नमः स्वर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः सर्वाय नमः सर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत् सोमस्य सूर्यस्य सर्वलिङ्गस्थापयति पाणिमन्त्रं पवित्रम् सद्यो जातं प्रबध्यामि सद्यो जाताय वै नमो नमः। भवेर्भवेनाति भवे भवस्वमान् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः ज्येष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः गुरुभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते सुरुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। पुरुषस्य विद्मसहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्र प्रचोदयात्। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दे प्रचोदयात्। तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात्। तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुड प्रचोदयात्। तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात्।
पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् वज्रनखाय विद्महे तीक्ष्णदग्रष्ट्राय धीमहि तन्नो नारसीकुम्भ प्रचोदयात् भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्य प्रचोदयात् वैश्वानराय विद्महे वालीलाय धीमहि तन्नो अग्नि प्रचोदयात् महादेवे च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्व प्रचोदयात् साई रामाय विद्महे आत्मारामाय धीमहि तन्नो बाबा प्रचोदयात् आञ्जनेयाय विद्महे रामदूताय धीमहि तन्नो हनुमत् प्रचोदयात् सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमा नित्यं विश्वं नारायणगं हरिं विश्वमेवेदं पुरुषस्तद्विश्वोपदेवते हरिं विश्वस्यात्मेश्वरगं शाश्वतगं शिवमच्युतं नारायणं महात्मेहं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मतत्त्वं नारायणः परः नारायणपरोऽध्यात्माध्यानं नारायणः परः यस्य किञ्चित् जगत्सर्वं दृश्यते श्रूयते अन्तर्बहिस्तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविवंशमध्यायन्तं विश्वशम्भुवम् पद्मरोगप्रदेशाजकं हृदयं व्याप्यलोमकम् अतो निश्चामितस्यान्त्याभ्यामुपरितिष्ठते बालमालाकुलं भाति विश्वस्यायतनं महद सन्ततं श्रावस्तुलं प्रत्यागमम् अस्यान्द्रसुतरकं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् अस्य मध्ये महानग्निर्विश्वार्तिर्विश्वतोमुखः ओग्रभगवचन्द्रष्टन्नाहारमजकविः अस्मयस्तत्सन्तदा सन्तामेदस्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अनियोऽर्ध्वाग्रस्तः येलतो यदमध्यस्था विद्युल्लेखे भवास्वरः एवारूगवत्तन्वे वेदाभा आस्वत्कणोपवा अस्याः शिखाया मध्ये परमा आत्मा व्यवस्थितः स ब्रह्म स शिव स हरिसेन्द्र सोऽक्षरः परमेश्वरान् सदगं सत्यं परं ब्रह्म पुरुषं कृष्णमङ्गलम् ऊर्ध्वयदम्बरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् जातवेदसे सुनवामसो ममराते हतो नितः दिवेदः सर्वपरिषदि दुर्गाणि विश्वनाभे वसुन्दन्दरिताध्यग्निः आमग्निवह्नां तपदा ज्वलन्तीं वैरोचनीं कर्मफले दुष्टाम् दुर्गां देवीं शरणमहं प्रपद्ये सुतरतरसे नमः अग्ने त्वं पारयानुभ्यो अस्मान् स्वस्तिभिर्दुर्गाणि विश्वा ओस्तमृत्वे बहुलानवर्वे भवातोकायतनयाय संयोः विश्वाणिनो दुर्गः जातमेतस्मिन् मन्ननापादुरितादिपर्ये अग्ने यत्रिवन्मनसा घृणाणोऽस्माकं बाध्यविदाधनूनां प्रदनादितकं सहमानमग्रमग्निकं भवे परमात्तदस्तात् सनपर्ये दुर्गार्विश्वासामध्ये बोधिदुरिताध्यग्निः रत्नोशिखमेढ्योद्भरे सनात्यहो दानव्यत्यदस्ये
पाञ्चाग्नेर्धनमं विप्रय स्वात्मभ्यं दशोपगमायुधस्व ओभिर्जुष्टमहिजो निषिक्तं तमेन्द्रविष्णारुणसञ्चरे माम् आगस्य भृष्टमवशम्बसा नो वैष्णवीं लोके हिमादयन्ताम् आत्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् मेधा देवी दशमाना नागात् विश्वासी भद्रा सुमनस्य माना तया दुष्टानुदमाना दुरुक्तान् बृहत्पदेव विददे सुवीराः तया दुष्टरुषर्भवति देवत्वया ब्रह्मागतश्रेयसत्वया तया दुष्टश्चित्रं विन्दते वसुसेनो जुषत्भद्रविणो न मेधे मेधां महीन्द्रो ददातु मेधां देवी सरस्वती मेधां मे अश्विना भुवावा दत्तां पुष्करत्रया अप्सरासु जया मेधा गन्धर्वेषु जयन्मनः दैवीं मेधा सरस्वती सामां मेधा सुरभिर्जुता स्वाहा आमां मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगदीशगम्याम् ऊर्ध्वस्वते मयसा विन्वमाना सामां मेधा सुप्रतीकाजुषन्तां मयि मेधां मयि प्रजां मयि अग्निस्तेजो ददातु मयि मेधां मयि प्रजा मयेन्द्रहिन्द्रियं ददातु मयि मेधां मयि प्रजा महि सूर्यो व्राजो ददातु हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् हरिः ओम् न कर्मणा न प्रजया धनेन त्यागेनैकेऽमृतत्वमानशो परेण नागं निहितं गुहायां विभ्राजते तद्यतयो विशन्ति वेदान्तविज्ञानसनित्यथार्था सन्न्यासयोगादितयशुद्धसत्त्वाः ते ब्रह्मलोके सुपरान्तकाले परामृतात्मरिमुच्यन्ते सर्वे अखरं विभावं परमेश्वबोधं यत्पुण्डरीकं परमद्यतग्रस्तम् तत्रापि सखरं गगनं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदादौ स्वरप्रोक्तो वेदान्ते स प्रतिष्ठितः तस्य प्रकृतिलीनस्य परस्य महेश्वरः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यबहुतो दैशभे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः यादिषु शिवतमा शिवं बभूव धेनुः शिवाजनव्यायादभदयानो रुद्रमृडय याते रुद्रशिवातनूरघोरा पापकाशिनी हयानस्तनुभाजन्तमया गिरिशन्धाभिजागसी यामि शृङ्गिरिशन्तहस्ते विभर्षस्तभे शिवान् गिरिध्रदानुकर्माहिगुंसे पुरुषं जगते शिवेण वचसा गिरिजाच्छावदामसि यथा नः सर्वमिज्जगत यक्ष्मकुं सुमना असत् अद्य वोचतद्विभक्ता प्रथमो दैव्योऽभिषगे अहीगुश्च सर्वान् जम्बयन् सर्वाच्चयातु धान्यः असौ यस्ताम्रो अरुणतमभ्रस्व मङ्गलः ये क्षेमागुं रुद्रा अभितो दिक्षुश्रुता सहस्रसो वैशागुं नेणहीमहे असौव्यो वसर्पधिनीरग्रीवोऽभिलोहितः हृदैनं गोपादृशन्नदृशन्नदहार्यः हृदैनं विश्वाभूतानि सुदृष्टो मृडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अधो ये अस्य सत्त्वानोऽहं देभ्यो करन्नमः प्रमुञ्चन्मनस्तमयोराग्नयोर्जाम् याश्च देहस्तयुजपराधा भगवो मम अभजत्यनुस्त्वगुं सहस्राच्च शते शते निशीरिशल्याणामुखा शिवो नः सुमना भव विद्यन्तनर्कवर्धिनो विशल्यो बाणभागुं हुता अनेशन्नस्येषु महापुरस्य निषङ्गतिः याते धर्मीदुष्टमहस्ते बभूव चेतनुः तयास्मान् विश्वदस्त्व यक्ष्मया परिभुजा नमस्ते अस्त्वायुधायान तथाय धृष्टवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिधे धन्वनो हेतुरस्मान् वृणक्तु विश्वतः अथो येषुस्तभारे अस्मन्निदेहितम्
शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। हर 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 ओम नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शृंगाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थाय च गोल्याय च नमः वार्याय च भार्याय च नमः प्रसरणाय जोत्तरणाय च नमः आधार्याय च लाध्याय च नमः शश्व्याय च फेन्याय च नमः सिगत्याय च प्रभाख्याय च ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् संचमय मयश्च मे प्रियं च मे कामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वत्सश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे श्रेयमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे रसोश्च मे श्रेयं च मे लयश्च मरुतं च मे अमृतं च मे यक्ष्मं च मे रामयश्च मे देवादुश्च मे दीर्घायुध्वं च मे नमित्रं च मे मयं च मे सुगं च मे श्रेणं च मे सोषा च मे सुधिरं च मे सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रवात् सभूमिं विश्वतो भृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदकं सर्वम् यद्बोधं यश्च भव्यम् उदामृतत्वस्येषाणः यदन्नेनाधिरोहति एतावानस्य महिमा अधोज्जायागुष्टपूरुषः आदोऽस्य विश्वाभूतानि प्रपादस्यामृतं दिवे प्रपादोऽर्कोदयेत्पुरुषः आदोऽस्येहात्मवात्मनः तथा विश्वं वक्रामद आसनानसने अभि अस्माद्विराड जायत यराजो अधिपूरुषः यदाधो अत्यरिच्यत पश्चाद्भूमिवदो पुरः यत्पुरुषेण अभिषः एवा यज्ञमदन्वतः अदन्तो अस्यासीदाज्यम् रेष्मयत्मसरद्दभिः सप्ताशासन्वरिदयः शब्दक्रमिदकृताः एवा यत्यज्ञन्दन्वानाः अबद्धन् पुरुषं वशुम् तन्यज्ञं परेशे प्रोक्षन् पुरुषं जातमकृतः तेन देवाय जन्त आद्यार्षयश्चये तस्मादज्ञात् सर्वदा सम्प्रतं प्रसाद्यम् अजोगस्तागच्चक्रे वायव्यान् आरण्यान् ग्राम्यांशये तस्मादज्ञात् सर्वदा तस्सामानि जग्धरे सन्दागं जग्धरे तस्माद् अदस्तस्मान् जायत तस्मादस्मादायन्त एकशो भयादतः आवोह जग्धरे तस्माद् अस्माज्जाताजावयः यत्पुरुषं यदुः अतिताभ्यकल्पयन् मुखं कृमस्य कौ बाहो काहुरोपादा उच्यते ब्राह्मणो मुखमासीत् बाहुराजन्यकृतः ओरोदस्य त्वैष्यः अभ्यागं शूद्रो जायत चन्द्रमा मनसो जातः चक्षो सूर्यो जायत भादीन्द्रस्याग्निश्च प्राणाद्वायुरजायत आभ्यामाजितन्तरिक्षम् शीष्णोऽध्यौ समवर्तत अभ्यां भौमिर्दस्तोत्राद् तथा लोकागम् अकल्पयन् वेदागभेदं पुरुषं महन्तम्
आदित्यवर्णं तमसस्तु भारे सर्वाणि रूपाणि विजित्यधीरः नामानि कृत्वा विमदने यदास्ते आदापुरस्ताद्मुदाधार अग्रप्रविद्वान् सत्त्वसस्कृता अमेवं विद्वान् नम्रतह्यमवदे अन्यपन्थायनाय विद्यते यज्ञेन यज्ञमयजन्तदेवाः तानि धर्माणि प्रथमान्यासन् ते अनागं महिमानस्य सन्ते अत्र पूर्वे साध्या सन्ति देवाः ॐ नमो नारायणाय ॐ अभ्यस्सम्बोधप्रदवेरसाच्च पुष्पकर्मण समवर्तसादि अस्य त्वष्टाविदधूपमेदे तत्पुरुषसमाचारमग्रे राहवेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् त्वमेवं विद्वान्नं मृतह्यमवदे अन्यपन्था विद्यते ह्यनाय प्रजापतिश्चर्तगर्भेऽन्तः अजायमानो बहुधा विजायते तस्य देहा परिजानन्ति योनिम् अरेर्घेणां पदमिच्छन्ति भेदसः ओ देवेभ्यादपदे ओ देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः अमोरुषाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवाग्रे तुब्रुवन् तस्वैवं ब्राह्मणो विद्यात् तस्य देवा संवदेः ह्रीश्चते लक्ष्मीश्चपत्न्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो व्याक्तम् इष्टं मनिषाणाम् अमुं मनिषाणाम् सर्वं मनिषाणाम् तच्छयोरावृणीमहे दातुं यज्ञाय दातुं यज्ञपदे दैवीर्स्वस्तिरस्तुनः अस्तर्मानुषेभ्यः ऊर्ध्वं जगातु भेदम् तन्नो अस्तु धिमते पञ्चदुष्पदे ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः ओम् अदक्षरपदभ्रष्टं मात्राहीनं दयद्भवेत् तत्सर्वं क्षम्यतां देव नारायणि नमोऽस्तुते विदर्भबिन्दुमात्राणि पदपादाक्षराणि च यवनानि चातिरिक्तानि नमस्मदा ईश्वरः अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मां मत्वा क्षमस्वदा ईश्वरः अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षसा ईश्वरः तत्सत्त्वईश्वरार्पणमस्तु श्रीगुरुभ्यो नमः हरिः गणपति ओम जय गणपति ओम जय गणपति ओम जय गणपति ओम जय गणपति ओम गजमुख वरदा गणपति ओम गजमुख वरदा गणपति ओम गणपति ओम
साई नाम गाते चलो, हरि नाम गाते चलो, साई नाम गाते चलो, हरि नाम गाते चलो, साई नाम गाते चलो, माधव गोविंद गोविंद माधव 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 नाम गाते चलो, हरि नाम गाते चलो, साई नाम गाते चलो, हरि नाम गाते चलो, साई नाम गाते चलो, गोविंद विठला गोपाल विठला, जय सती विठला जय साई विठला, जय साई विठला जय सती विठला जय साई विठला, सती विठला जय साई विठला, माधव गोविंद गोविंद माधव नाम गाते चलो, माधव गोविंद गोविंद माधव
महावीर बुध नाम बोलो गोविंद बोलो गोपाल बोलो गोपाल बोलो ये नाम सारे है जीवन सहारे नाम सारे है जीवन सहारे के खोलते हजारे मर्द के खोलते हजारे नाम चाहो वो नाम बोलो जो नाम चाहो वो नाम बोलो बस बोलो हाँ बस बोलो बस बोलो महावीर बुध
प्रेम ईश्वर है, ईश्वर प्रेम
ईश्वर प्रेम रत्न विभूषित भवानी नाम बोलो साई नाम बोलो साई श्याम घन श्याम जय बोलो राम नाम बोलो साई नाम बोलो साई श्याम घन श्याम जय बोलो नाम बोलो साई नाम बोलो साई श्याम घन श्याम जय बोलो राम नाम बोलो साई नाम बोलो साई श्याम घन श्याम जय बोलो नाम बोलो साई नाम बोलो बोलो साई श्याम घन श्याम जय बोलो शांति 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 समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु ॐ
जय बोलो भगवान श्री सत्य साई बाबा जी की जय।